येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति जनैर्मुनैर्महर्षिभिरहर्दिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। वयम् इदानीम् आरम्भं कुर्मः। अस्माकं गतसप्ताहस्य विषयस्य अनुवर्तनम् इदानीं तव्य अनीयरः इति अस्माभिः आरब्धं सूत्रम्। तत्र वयं सूत्रार्थं दृष्टवन्तः। धातोः एते प्रत्ययाः स्युः। कृत्यप्रत्ययानां विषयः चलति। कृत्यप्रत्ययानां विषये तत्र सूत्रं विधिसूत्रं प्रथमं तव्य अनीयरः इति। धातोः एते प्रत्ययाः स्युः इति उक्तं। तत्र तव्यत् तव्य अनीयर इति प्रत्ययत्रयं। तत्र तकार रेफौ स्वरार्थौ इति उक्तम्। अर्थात् तत्र तकारस्य प्रयोगः अनन्तरम् अनीयर प्रत्यये रेफः च स्वरनिमित्तम् इति उक्तं। तस्मिन् विषयेपि अहं गतसप्ताहे विवरणं कृतवान्। तर्हि तदनन्तरं पुनः अग्रे अस्माकं विषयः अग्रे अनुवर्तते। तत्र किमस्ति, तत्र प्रथमम् उदाहरणमस्ति। तत्र द्विप्रकारकम् उदाहरणं दत्तमस्ति। एथितव्यम् इति एक तव्यत् प्रत्ययस्य अनन्तरम् एधनीयम् इति तत्र एध धातोः तव्य अनन्तरम् अनीयरूपं तत्र सेट् अस्ति। तत्र इट् सहित सेट् धातुः अस्ति। अनन्तरम् अपर एक अनिट् धातुः अस्ति। इडागमः तत्र न भवति। अनिट् धातुः अस्ति चिन्यचयने इति धातु। तत्रापि एकं चेतव्यं चयनीयम् इति रूपद्वयं दत्तमस्ति। प्रक्रियायाः यदा इदानीम् आरम्भसमये अहं किञ्चित् प्रक्रियां भवते दर्शयामि। केचन नवीनाः व्याकरणे इदानीं प्रविष्टाः सन्ति इति कृत्वा अहं तत्र प्रक्रियां दर्शयामि। तदनन्तरं किञ्चित् अग्रे वयं गच्छामः। पुनः मम मौखिकं विवरणं पर्याप्तं भवेत् इति अहं पश्यामि। सद्य वयम् एथितव्यम् इति रूपसिद्धि कथं भवति इति वयं पश्यामः। किञ्चित् विस्तरेण भवति एतत्, कारणं तत्र कानिचन पूर्वसूत्राणि अपि अस्माभिः द्रष्टव्यानि भवन्ति। कारणं कृदन्तप्रकरणं तु लघुसिद्धान्तकौमुद्याः तत्र उत्तरार्धे अस्ति इति कृत्वा तत्र इतः पूर्वं कानिचन सूत्राणि आगतानि सन्ति। तेषामपि किञ्चित् परिचयः अत्र अपेक्षितः भवति। तद् समयानुसारम् अहं विवरणं करिष्यामि। तत्र तस्मिन् विषये चिन्ता न करणीया। इदानीं वयं पश्यामः। तत्र एवमस्ति, प्रथमं रूपं तत्र अस्ति एथितव्यम् इति रूपम् अस्ति। एथितव्यम् इति तत्र प्रथमं रूपम् अस्ति। तस्य प्रक्रियां वयं दृष्ट्वा वयम् अग्रे गच्छामः। अहं किञ्चित् अत्र दर्शयितुं प्रयत्नं करिष्यामि। तत्र एध धातु गतसप्ताहे वयम् आरब्धवन्तः। तत्र एध धातु एत धातोः अनेन सूत्रेण तव्य अनीयरः इति सूत्रेण तत्र कः प्रत्ययः भवति? तव्य वा भवतु तव्यत् वा भवतु, अत्र अवशिष्यते तु तव्य इत्येव अवशिष्यते। अर्थात् तव्यत् भवति चेदपि तकारस्य तत्र लोपः भवति। तर्हि इदानीम् एवम् अस्ति। एध तव्य इति तिष्ठति। अनन्तरं वयं जानीमः कृत्यप्रत्ययानां प्रयोगः केवलं भावार्थे भवति, कर्मार्थे भवति केवलमिति सामान्यतः, अर्थात् उत्सर्गरूपेण तत्र एवं सामान्यरूपेण कुत्रचित् भवति कर्तरिप्रयोगः भवति, तद् विशेषविधिना तत् सूच्यते। तत् सर्वत्र न भवति, कुत्रचित् भवति, तद् विशेषविधिना सूच्यते। इदानीम् एध अनन्तरं तव्य अभवत्। गतदिवसे अहं पृष्टवान् तव्य इति प्रत्ययः
सार्वधातुकः वा आर्धधातुकः इति। यदा आर्धधातुकं शेषः इति भवन्तः जानन्ति, तेन कारणेन भवन्तः एव उक्तवन्तः तव्यप्रत्ययः आर्धधातुकः इति। तर्हि वयं तदनन्तरम् अर्थात् तव्य इति प्रत्ययस्य इदानीम् आर्धधातुकसंज्ञा अस्ति। आर्धधातुकसंज्ञा अस्ति इति कृत्वा तत्र एवमस्ति, एकं सूत्रम् अस्माभिः द्रष्टव्यं। भवन्तः जानन्ति, यदि वल् इति प्रत्याहारः, वल् प्रत्याहारे तत्र हयवरट् इति माहेश्वरसूत्रस्य वकारात् आरभ्य ल इति हल् इत्यस्य ल हल् पर्यन्तं ये वर्णाः भवन्ति, तैः वर्णैः ये प्रत्ययाः आरभन्ते ते वलादि प्रत्ययाः इत्युच्यन्ते। कः प्रत्ययः? वल्, वलादि प्रत्ययः। तत्र वलादि प्रत्ययः इत्युच्यन्ते। तत्र प्रत्याहारः अस्ति वल् इति प्रत्याहारः। वल् इति प्रत्याहारः भवति। वल् प्रत्याहारः नाम कुतः कियत् पर्यन्तं भवति? हयवरट् इति सूत्रस्य वकारात् आरभ्य, हयवरट् इति सूत्रस्य वकारात् आरभ्य हल् इति अन्तिमसूत्रपर्यन्तं ये वर्णाः भवन्ति ते वल् इति प्रत्याहारे अन्तर्भवन्ति। वल् प्रत्याहार आदि इति वलादि। यदा अत्र पश्यतु, तव्य इति प्रत्ययः, तव्य इति प्रत्ययः कचट तप इति तत्र खप चटत चटतव इत्यत्र तकारः भवति इति कृत्वा तव्य प्रत्ययः वलादि अस्ति। तव्य प्रत्ययः वलादि अस्ति। तव्य प्रत्ययः वलादि अस्ति इति कृत्वा एकं सूत्रम् अस्ति। किं सूत्रम् अस्ति तत्र? तत्र सूत्रम् अस्ति आर्धधातुकस्य इड्वलादेः इति एकं सूत्रम्। आर्धधातुकस्य इड्वलादेः इति सूत्रमस्ति। केवलं भवतां परिचयाय सूत्रम् अत्र दर्शयामि। एतदस्ति सूत्रम् आर्धधातुकस्य इड्वलादेः इति अष्टाध्याय्यां 7 to 35 संख्या, सूत्रसंख्या आर्धधातुकस्य इड्वलादेः इति सूत्रं। तेन सूत्रेण पश्यतु, तत्र वलादेः आर्धधातुकस्य इट् भवति। तत्र आर्धधातुकप्रत्ययः भवति, अनन्तरं सः प्रत्ययः वलादि अपि भवति। वलादि इत्युक्ते वल् प्रत्याहारेण आरभते, वल् प्रत्याहारेण आरभते। तर्हि वलादि अपि भवति। सूत्रार्थः वलादि आर्धधातुकप्रत्ययस्य इट आगमः स्यात्, इट आगमः भवति इति सूत्रार्थः। अत्र भवन्तः सूत्रार्थं द्रष्टुं शक्नुवन्ति। तत्र यदा उदाहरणाय पश्यतु, भवन्तः अत्र कानिचन उदाहरणानि दत्तानि सन्ति। यदा पश्यतु, तकारादि प्रत्ययः, तकारादि यदि आदौ भवति चेत् इडागमः भवति। पश्यतु, अर्च प्लस् तृच् अर्चिता इति भवति, तत्र इडागमः आगतः। अर्च इ तृ अर्चिता। सकारादि प्रत्ययः यदा भवति, सकारादि प्रत्ययः भवति चेत् तत्रापि एवं भवति। पश्यतु, लिख स्या तिप् लेखिष्यति, तत्र लेखि इति इकारः दृश्यते, तद् इटागमः अस्ति। तदनन्तरं पुनः थकारादि प्रत्ययः, तत्र पश्यतु, चल धातु, चल धातोः लिट् लकारस्य मध्यम पुरुष एकवचनं। पश्यतु, तत्र चल थल चेलिथा इति, तत्र इडागमः दृश्यते। वकारादि प्रत्ययः पेचिवा इति दृश्यते। मकारादि प्रत्ययः जहसिमा इति प्रत्ययः। तत्र सर्व उदाहरणानि दत्तानि सन्ति। हस धातु लिट् लकारः उत्तम पुरुष एकवचनं। धकारादि प्रत्ययः स्पर्ध धातु लिट् लकारः मध्यम पुरुष बहुवचनं। स्पर्ध द्वे पस्पर्धिद्वे इति रूपं। पश्यतु, एतत् केवलम् अहं भिन्न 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 प्रयोगेषु कथम् इडागमः दृश्यते इति दर्शयितुम् एतं भागम् उक्तवान्। अर्थात् सर्वत्र तत्र इकारः श्रूयते। सः इकारः यदा अर्चिता इत्यत्र इ, लेखिष्यति इत्यत्र इ, चेलिथा इत्यत्र इकारः, पेचिव इत्यत्र इकारः, जहसिमा इत्यत्र इकारः, पस्पर्धिद्वे इत्यत्र इकारः। अहं बुद्ध्या एव एतानि उदाहरणानि उदाहरणरूपेण वयं किं जानीमः, वयं किं न जानीमः इति एकवारं ज्ञानं बहु अनिवार्यमस्ति। तेन अग्रे पठितुं मनः अधिकं भवति। कारणम् अत्रत्य रूपाणि कति जनाः अस्मासु जानन्ति इति मम तदेक बिग् क्वश्चन् मार्क् भवति। अर्थात्
वयं यद् जानीमः तद् बहु अल्पमस्ति, अत्यन्तम् अल्पमस्ति, अस्माभिः बहु अग्रे गन्तव्यं भवति इति तस्य आशयः। पश्यतु अग्रे आर्धधातुकं शेषः इति अधिकारे कारणम् आर्धधातुकसंज्ञा भवति यत्र तत्र एतद् भवति। तावदेव अहम् अत्र विवरणं कर्तुम् इच्छामि। पर्याप्तमस्ति अस्माकं कृते। केवलं सिद्धान्तकौमुदी सूत्रार्थं पश्यतु। वलादेः आर्धधातुकस्य इडागमः स्यात् इति सूत्रार्थः। किमस्ति? वलादेः आर्धधातुकस्य इडागमः स्यात्। वलादि आर्धधातुक प्रत्ययः अर्थात वल प्रत्याहारेण आरभ्यमाणः वल आर्धधातुक प्रत्ययः तस्मात् इडागमः भवति इति तस्य आशयः। तत्र स्पष्टमस्ति एतेन कारणेन इडागम विषयः इदानीं ज्ञातः। अर्थात् परन्तु इडागमः सर्वत्र भवति इति नास्ति। ये धातवः सेट् भवति, इट् सहित धातवः भवन्ति तेषां भवति, केचन अनिट् धातवः भवन्ति तत्र न भवन्ति। भवन्तः यदा अहं तद्दिने उक्तवान् अष्टाध्यायी इति तत्र ऐप् अस्ति, यदा भवन्तः धातुपाठं पश्यति धातुपाठे तद् दृश्यते सेट् अनिट् इति दृश्यते। एते धातवः सेट् धातवः, एते धातवः अनिट् धातवः। सेट् इत्युक्ते इट् सहित धातवः, अनिट् इत्युक्ते इट् रहित धातवः, तत्र इट् न भवन्ति। तदहम् आदौ मम गतसप्ताहस्य विवरणे अहम् उक्तवान् धातोः एट् ईट् सेट् अनन्तरम् अनिट् इत्याधारेण रूपेषु भेदाः भवन्ति। तत्सर्वम् अनुभवेन भवति। तदेकदिनं केवलं कण्ठस्थीकरणेन तद् तथा न भवति। तद् प्रयोगं कृत्वा प्रयोगानुभवेन तद् भवति, निरन्तर अभ्यासेन भवति। तेन किं करणीयं भवति? यदा शनैः शनैः शास्त्राध्ययनं करणीयम् इत्यर्थः। अग्रे गच्छामः। इदानीम् अस्माकं विषयः अनुवर्तते। इदानीम् एध तव्य इति भवन्तः ज्ञातवन्तः। इदानीं वयम् अग्रे गच्छामः। इदानीम् इडागमः तु भवति। कस्य इडागमः भवति? तव्यप्रत्ययस्य। तत्र एवमस्ति खलु, तव्यप्रत्ययस्य भवति खलु। अत्र आर्धधातुकस्य इट् आगमः भवति। आगमः भवति, आगमः भवति इत्युक्ते तद् समीपं भवति इत्यर्थः। इदानीं तव्य इत्यस्य पूर्वम् इडागमः भवति वा अथवा परम् इडागमः भवति वा इति अपरः एकः विषयः। कुत्र भवति? इट् इति आगमः उक्तम्। तव्यप्रत्ययस्य इट् इति आगमः। आगमः इति भाले पुण्ड्रवद आगमः इति उच्यते। भाले पुण्ड्रवद आगमः, स्थाने शत्रुवद आदेशः। कथमस्ति? स्थाने शत्रुवद आदेशः। आदेशः रिप्लेस् करोति, निष्कासयति, अनन्तरं स्वयम् उपविशति। आगमः तथा न भवति। आगमः पार्श्वम् आगत्य मित्रवत् उपविशति। तेन कारणेन आदेश शत्रुवद आदेशः मित्रवद आगमः इत्युच्यते। शत्रुवद आगमः किमर्थं? सः निष्कासयति। आगमः कथमस्ति? मित्रवत् भवति, आगत्य पार्श्वे स्नेहेन उपविशति, तत्र बाधां न जनयति। परन्तु इदानीम् उपवेशनं कुत्र? तव्य इत्यस्य पूर्वं भवति वा तव्य इत्यस्य परं भवति वा इट् इति विषयः। तर्हि तस्य यदा यत्र यत्र एतादृश नियमसमस्या भवति कुत्र भवेत् इति तत्र परिभाषासूत्राणि अस्माकं प्रयोगाय भवति, प्रयोजनाय भवति। परिभाषासूत्रं भवति। तत्र पश्यतु, इदानीम् इट् इति पूर्वं भवति वा परं भवति वा? एतद् इदानीं वयं 40 जनाः उपविशामः। अहं भवन्तं पृच्छामि, अत्र किञ्चित् वोटिंग द्वारा न भवति। यदि भवतां 25 जनाः पूर्वमिति वदन्ति, 15 जनाः परमिति वदन्ति, तर्हि पूर्वं स्वीकरोमि इति अत्र शास्त्रं न प्रवर्तते। शास्त्रस्य नियमः अस्ति, यदा अधिकजनाः वदन्ति इति कृत्वा पूर्वं वा, न्यूनजनाः वदन्ति इति कृत्वा परं वा, तथा शास्त्रं न प्रवर्तते। शास्त्रस्य नियमः भवति, तत्र परिभाषाः भवन्ति। परिभाषाः इत्युक्ते अहं गतसप्ताहेपि उक्तवान्, अनियमे नियमकारिणी परिभाषा। परिभाषा इति अनियमे नियमकारिणी परिभाषा। तत्र नियमः भवति, तत् सूत्ररूपेणापि भवन्ति। वाचनिक आचार्यः स्वयम् अष्टाध्याय्यामपि परिभाषासूत्राणि कथितानि। तद्विहाय शास्त्रे इतरस्थानेषु अपि परिभाषाः भवन्ति। समयानुगुणं वयं पश्यामः। एकैकस्य विवरणम् अहं करिष्यामि। इदानीम् अत्र वयं पश्यामः, अत्र इट् इति आगमः। इदानीम् आगमः कः अस्ति? इट् इति आगमः अस्ति। कः आगमः? इट् इति आगमः। तर्हि तस्य इट् आगमस्य
तत्र किं भवति टकारः इत् भवति इट्टागमस्य तकारः इत् भवति तकारः कारणं तत्र वयं जानीमः तत्र किमस्ति टकारः इति अन्तिमस्वरः यदा आगमः वा भवतु आदेशः वा भवतु तस्य तु अन्तिमवर्णः तु तत्र किं भवति इत्संज्ञकः भवति तद् अत्यन्तप्राथमिकनियमः अहं तस्मिन् विषये इदानीं न वदामि पश्यतु अत्र इट् इति आगमः इट् आर्धधातुकस्य इड्वलादेः इति इट् आगमः इट् आगमस्य टकारः इत् भवति टकारः इत् भवति चेत् एतस्य नाम किं भवति एतस्य आगमस्य नाम किं भवति एतद् इदानीम् एतस्य किञ्चित् वयं टेक्निकली वयं वदामः एतस्य नाम अस्ति टित् इति उच्यते एतस्य नाम वयं एतस्य नाम टित् इति भवति टित् इति एतद् भवति टित् टित् इति भवति तर्हि टित् भवति इति कृत्वा तस्य किं भवति तत्र एकः नियमः अस्ति सः नियमः भवति वयं पश्यामः आद्यन्तौ टकितौ इति कश्चन नियमः अस्ति आद्यन्तौ टकितौ इति कश्चन नियमः तदेकं परिभाषासूत्रमस्ति आद्यन्तौ टकितौ इति परिभाषासूत्रं तत्र परिभाषायाम् अहं दर्शयामि आद्यन्तौ टकितौ इति अस्ति एकनिमेषः अत्र एतद् किञ्चित् आद्यन्तौ टकितौ इति दृश्यते एकः परिभाषानियमः एषः परिभाषानियमः अस्ति तत्र यदि प्रत्यय यदि आगमः वा आगमः टित् भवति तर्हि तद् पूर्वं भवति कित् भवति तर्हि परं भवति इति आद्यन्तौ टकितौ इति टितागमः स्थानिनः आदौ आगच्छति कित्तागमः स्थानिनः अन्ते आगच्छति इति अस्ति कथमस्ति टित्तागमः स्थानिनः आदौ आगच्छति कित्तागमः स्थानिनः अन्ते आगच्छति इति तत्र आद्यन्तौ टकितौ इति एकं सूत्रं परिभाषासूत्रम् एतत् टित् आगमः स्थानिनः आदौ भवति स्थानी इत्युक्ते अत्र तव्य अत्र स्थानी इत्युक्ते तव्य भवति तर्हि तव्य इत्यस्य यदि टित्तागमः भवति स्थानिनः पूर्वं भवति कित्तागमः भवति स्थानिनः परं भवति अन्ते भवति इति परिभाषा आद्यन्तौ टकितौ इति परिभाषा अस्ति इति अस्ति तर्हि तत्र वयं पश्यामः इदानीम् अस्माकं प्रक्रियायां वयं भवन्तः वदन्ति इदानीम् इट् इति आगमः इट् आगमः पूर्वम् उक्तवान् किमस्ति एतत् टित् अस्ति टित् अस्ति इति कृत्वा एतस्य टकारस्य लोपः भवति टकारस्य लोपः भवति चेत् इदानीं भवन्तः वदन्तु तव्यप्रत्ययस्य पूर्वम् इटागमः भवति वा परम् इटागमः भवति वा पूर्वं भवति रैट् पूर्वं भवति तर्हि वयं कथं रूपम् इति वयं पश्यामः इदानीं एकनिमेषः इदानीं एध धातोः पुनः इटागमः भवति एध इति धातु इ इति एतत् भवति तदनन्तरं पुनः तव्य इति भवति एध इ तव्या इति जातम् एध इ तव्या इति जातमस्ति स्पष्टमस्ति इदानीम् एध इ तव्य इति जाते एध प्लस् इ तत्र वर्णसम्मेलनं भवति यदा एक व्यञ्जनवर्णः तदनन्तरम् एक स्वरवर्णः भवति स्वयमेव मिलन्ति तर्हि एध इ एधि अनन्तरं पुनः किं भवति एधि प्लस् तव्य एधि तव्या इति भवति पश्यतु इति एवं रूपं भवति पश्यतु एध तव्या तत्र अर्धधातुकं शेषः इति तत्र तस्य अर्धधातुकसंज्ञा अर्धधातुकसंज्ञोत्तरं पुनः अर्धधातुकस्य इड्वलादेः इति इडागमः इडागमे तत्र टकारस्य संज्ञा तर्हि एध इ तव्या इति भवति तत्र कुत्र तस्य पोजिशन् कुत्र भवति इति तद्वयं ज्ञातवन्तः आद्यन्तौ टकितौ इति तदाधारेण तव्यप्रत्ययस्य पूर्वं भवति तद् आदौ भवति एध इ तव्या एधि तव्या इति रूपं भवति तत्र
अस्माकं तत्र एथितव्यम् इति नपुंसकलिङ्गं रूपं दत्तमस्ति। अर्थात् एथितव्यम् इति यदि कर्मणि प्रयोगे भवति चेत् तत्र एथितव्यम् इति तत्र रूपमस्ति, तत्र एथितव्यम् इति नपुंसकलिङ्गं रूपमस्ति। इदानीम् अस्माकं हस्ते प्रातिपदिकम् अस्ति। इदानीम् एथितव्य इति रूपं भवति। तत्र एकं सूत्रं प्रवर्तते, कृत् तद्धित समासाश्च इति एकं सूत्रं। तद् अजन्तपुल्लिङ्गप्रकरणे तत्र द्वितीयं सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति। तत्र कृत् तद्धित समासाश्च इति सूत्रं। तत्र तेन सूत्रेण कृत्तद्धित समासाश्च इति सूत्रेण अहम् एकवारं किञ्चित् अधिकसमयं गच्छति इति कृत्वा तथापि अहं दर्शयामि एकवारम् आरम्भं कृत्वा। पश्यामः यदि ओपन् भवति वा इति। अस्ति। कृत्तद्धित समासाश्च इति तत्र सूत्रं भवति। कृत्त एतेन सूत्रेण तत्र पश्यतु, कृत् प्रत्ययान्तानां तद्धित प्रत्ययान्तानां समासानां च प्रातिपदिकम् इति संज्ञा भवति। प्रातिपदिकम् इति संज्ञा केषां केषां भवति? कृत् प्रत्ययान्तानां तद्धित प्रत्ययान्तानां, समास प्रत्ययान्तानाम् इति न वक्तव्यं, समासानां तत्र प्रत्ययः नास्ति, समासानां किं भवति? का संज्ञा भवति? कृत् प्रत्ययान्त शब्दाः, तद्धित प्रत्ययान्त शब्दाः तथा सामासिक शब्दाः प्रातिपदिक संज्ञां प्राप्नुवन्ति। प्रातिपदिक संज्ञां प्राप्नुवन्ति कथं? कृत् प्रत्ययान्त शब्दाः, तद्धित प्रत्ययान्त शब्दाः, सामासिक शब्दाः किं प्राप्नुवन्ति? प्रातिपदिक संज्ञां प्राप्नुवन्ति। प्रातिपदिकम् इति अन्वर्थ संज्ञा अस्ति। प्रातिपदिकम् इति अन्वर्थ संज्ञा अस्ति। किमर्थं वयं प्रातिपदिकम् इति वदामः? एषः अपि एकः विषयः अस्ति, अस्माभिः ज्ञातव्यमस्ति। किमस्ति प्रातिपदिकम् इत्युक्ते? किमस्ति प्रातिपदिकम् इत्युक्ते? प्रतिपदं भवति इति प्रातिपदिकं। प्रतिपदं भवति तत् कुत्र प्रतिपदं भवति? यदा उदाहरणाय वयं पश्यामः, रामः इति शब्दं स्वीकुर्मः, राम इति प्रातिपदिकं स्वीकुर्मः। यदा वयं तस्य सिद्धरूपं पश्यामः तर्हि कथं भवति? रामः, रामौ, रामाः, रामं, रामौ, रामान्, रामेण, रामाभ्यां, रामैः, एवमेवम् अग्रे सप्तमी पर्यन्तं चलति। पश्यतु भवन्तः, तत्र भेदः कस्य भवति? प्रत्ययानां भेदः भवति। तत्र रामः, रामौ, रामाः इति तस्य राम इति भागस्य भेदः न भवति, परिवर्तनं न भवति, तथैव तिष्ठति। प्रतिपदं राम अस्ति, प्रतिपदमस्ति, एकसिद्धरूपे सप्तविभक्तिषु समानमेव तिष्ठति राम इति। तेन कारणेन प्रतिपदे भवं प्रातिपदिकं, प्रतिपदमस्ति तत्, तेन कारणेन प्रातिपदिकम् इत्युच्यते इति एकं लौकिकं विवरणम्। अर्थवदधातुरप्रत्यय प्रातिपदिकम् इति शास्त्रीयं विवरणं भिन्नम्। अस्तु नाम तेन सह इदानीं कृत् तद्धित समासानां प्रातिपदिक संज्ञा अस्ति। प्रातिपदिक संज्ञा भवति चेत् इदानीं पश्यामः, इदानीम् एथितव्य इति शब्दः, एतस्य शब्दस्य इदानीं प्रातिपदिक संज्ञा भवति। प्रातिपदिक संज्ञा भवति चेत् तस्मात् कस्यापि विभक्ति प्रत्ययः तु भवत्येव, एकस्यापि कस्यापि विभक्तेः प्रत्ययः भवति। तत्र वयं तु प्रथमा एकवचनं पश्यामः उदाहरणाय। प्रथमाम् एकवचनं दृष्ट्वा वयम् अग्रे गच्छामः। तत्र वयं प्रथमा एकवचने प्रत्ययः भवति। कः प्रत्ययः? स्वौ च समौ षष्ठाभ्यां बिस् इति सूत्रं भवन्तः जानन्ति। भवन्तः अत्यन्तं तादृश यदा किमपि एतादृशसूत्राणि तु भवन्तः जानन्ति इति मन्ये, अन्यथा भवन्तः अजन्तपुल्लिङ्गप्रकरणं पश्यतु। यदि कृत्तद्धितसमासाश्च इति सूत्रेण एतस्य प्रातिपदिकसंज्ञा अभवत्, प्रातिपदिकसंज्ञा उत्तरं तत्र प्रथमा एकवचनस्य एकः प्रत्ययः, तत्र सुप्रत्ययः कृतः अस्माभिः। सुप्रत्यये उकारः इत्संज्ञकः भवति, सुप्रत्ययस्य इत्संज्ञा भवति इति कृत्वा तत्र किम् अवशिष्यते? तत्र एथितव्य स इति अवशिष्यते, एथितव्य स इति अवशिष्यते। इदानीम् अत्र यद् उदाहरणं दत्तमस्ति तत् नपुंसकलिङ्गे दत्तमस्ति।
एतस्य वस्तुतः यदा पुल्लिङ्गशब्दः भवति चेत् एथितव्यः इति भवति, नपुंसकलिङ्गे भवति एथितव्यं भवति, स्त्रीलिङ्गे भवति चेत् एथितव्या इति भवति। अत्र उदाहरणं यद् दत्तमस्ति तद् नपुंसकलिङ्गे दत्तमस्ति। तत्र नपुंसकलिङ्गे दत्तमस्ति इति कृत्वा तत्र नपुंसकलिङ्गे यदि अकारान्त धातु भवति, अकारान्त प्रातिपदिकं भवति, अकारान्त प्रातिपदिकात् यदि प्रथमा एकवचनस्य प्रत्ययः भवति चेत् तस्य अतो अम् इति एकं सूत्रमस्ति। अतो अम् इति सूत्रं, तेन सूत्रेण भवन्तः द्रष्टुं शक्नुवन्ति नपुंसकलिङ्गप्रकरणे अतो अम् इति सूत्रेण तत्र सुप्रत्ययस्य स्थाने किं भवति, सुप्रत्ययस्य स्थाने अम् इति आदेशः भवति। कः आदेशः भवति? अम् इति आदेशः भवति। एवम् आदेशः भवति। अत्र अम् इति आदेशः भवति। तत्र पश्यतु, इदानीम् एधितव्य अम् इति अभवत्। इदानीं पश्यतु कथं प्रक्रियाः गच्छन्ति इति। एतेन प्रकारेण अस्माभिः प्रक्रिया करणीया अस्ति। एधतव्य, एध इडागमः ईतव्य, एधितव्य प्रथमा एकवचने सुप्रत्ययः, सुप्रत्ययस्य पुनः सका उकारस्य एथितव्य स, तदनन्तरम् एथितव्य अम् इति सुप्रत्ययस्य स्थाने यदि अकारान्त प्रातिपदिकं भवति, ह्रस्व अकारान्त प्रातिपदिकं भवति, तस्मात् नपुंसकलिङ्गे सुप्रत्ययस्य स्थाने अम् इति आदेशः भवति। सूत्रं भवन्तः स्मरन्तु, अतो अम् इति सूत्रम्, अतो अम् इति सूत्रं भवति। तस्य सूत्रस्य स्मरणं कर्तव्यम्। इदानीम् एधितव्य अम् इति अभवत्। इदानीम् इतोपि एकं सूत्रं करणीयमस्ति, अस्माभिः ज्ञातव्यमस्ति। तत् सूत्रमस्ति, एतदस्ति सूत्रम्, अहं दर्शयामि। अत्र सूत्रमस्ति अमि पूर्वः इति एकं सूत्रमस्ति अमि पूर्वः। यदि अक् वर्णात् परस्य अम् प्रत्यये परे पूर्वपरयोः एकं पूर्वरूपं भवति इति अस्ति। अर्थात् एवम् अधिकविवरणं न आवश्यकं। तत्र अम् प्रत्यये परे, अम् प्रत्यये परे, अम् प्रत्ययः परे अस्ति चेत् किं भवति, तत्र द्वयोः स्थाने पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः इति सन्धिनियमः। यदा यदा पदद्वयं समीपम् आगच्छति, पूर्वपदस्य अन्तिमवर्णः परपदस्य पूर्णवर्णः, एतयोः द्वयोः सन्धिः भवति। तर्हि सन्धि यण् सन्धिः अस्ति, अयवायावादि सन्धिः अस्ति, भिन्न भिन्न सन्धिः अस्ति। एवं पूर्वरूप एकादेशः अर्थात् द्वयोः वर्णयोः स्थाने पूर्वरूपः भवति। अत्र पश्यतु, अत्र एकः अकारः, अत्रापि एकः अकारः। भवन्तः जानन्ति, यदि द्वौ अकारौ समीपम् आगच्छतः तर्हि दीर्घः अपि भवितुम् अर्हति। अकस्सवर्णे दीर्घः इति नियमः अस्ति। परन्तु अत्र विशेषनियमः, यदि अम् प्रत्ययः परे भवति चेत् किं भवति, पूर्वरूप एकादेशः भवति। अर्थात् पूर्वपदं तस्य अन्तिमवर्णः अवशिष्यते, अम् इत्यस्य अकारस्य लोपः भवति। इत्युक्ते तद् न भवति, तत्र द्वयोः मिलित्वा एक अकारः भवति। तत् कः अकारः भवति? अत्र पूर्व अकारः। यदि पूर्वम् इकारः अस्ति चेत् इकारः भवति, पूर्वम् उकारः भवति चेत् उकारः भवति। तदेव पूर्वरूप एकादेशः इत्युच्यते। अत्र एधितव्य इत्यस्य अन्तिमवर्णः अकारः, तेन कारणेन अकारः भवति। यदि तस्मिन् स्थाने इकारः अस्ति तत्र इकारः भवति, उकारः अस्ति उकारः भवति। तर्हि इदानीं द्वयोः वर्णयोः तत्र अकारः अकारः अकारः, एधितव्य इत्यस्य अन्तिम अकारः, अनन्तरम् अम् इत्यस्य अन्तिम अकारः, एतौ द्वौ मिलित्वा किं भवति? एतौ द्वौ मिलित्वा किं रूपं भवति? इदानीम् अस्माकं प्रक्रिया, इदानीं भवन्तः किञ्चित् श्वासं त्यक्तुं शक्नुवन्ति। इदानीम् अस्माकं रूपं तु जातम्। इदानीम् एधितव्यम् इति रूपं जातम्। इदानीम् अस्माकं इति प्रक्रिया भवति। तेन कारणेन अहं सर्वदा वदामि, यद् बृहत् एक्सर्सैस् अस्ति, तेन किञ्चित् 4:30 उत्थातव्यं, सम्यक् वार्मप् कृत्वा व्याकरणं पठितुम् उपवेष्टव्यं। कारणम् एषा प्रक्रिया वस्तुतः किञ्चित् अभ्यासः अपेक्षितः। पश्यतु, इदानीम् एकवारम् अहं सर्वदा एतादृशं दीर्घप्रक्रिया विवरणं न करिष्यामि। तत् केवलम् आरम्भस्तरे अहं किञ्चित् एवं दर्शयामि। तदनन्तरं भवन्तः यदा ड्रैविङ्ग् अभ्यासः इव स्वयं सर्वम् आगच्छति, तेन कापि समस्या न भवति। यदा
यदा भवन्तः जानन्ति यदा वयं कार् ड्रैविंग् शिक्षणं कर्तुं गच्छामः तर्हि वयं जानीमः अरे बरे किं किं करणीयं भवति कति कति उपकरणानि अत्र सन्ति एतस्मिन् समये एतत् सर्वं कथं कार्यं करणीयम् इति तथा किमपि न भवति एकसप्ताहस्य अभ्यासोत्तरं स्वयं कर्तुं शक्नुवन्ति सर्वे तत्र किमपि नास्ति परन्तु एकसप्ताहस्य सः कालः महत्त्वपूर्णः सः कालः अत्यन्तं महत्त्वपूर्णः तत्र तद् भवन्तः कथं सक्सेस्फुली कंप्लीट कुर्वन्ति तस्य उपरि अग्रिमगमनं भवति अस्माकम् अस्तु नाम पुनरेकवारं पश्यामः वयम् एतव्य एथ ईतव्य तदनन्तरम् इडागमः अनन्तरं तत्र प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञोत्तरं सुप्रत्ययः सुप्रत्ययस्य उकारस्य संज्ञालोपः तदनन्तरं सुप्रत्ययस्य अतो अम् इति सूत्रेण तत्र अमादेशः तर्हि एतितव्यम् एधितव्य इति रूपम् अम् इति तस्य पुनः अमिपूर्वः इति सूत्रेण तत्र किं भवति अमिपूर्वम् इति सूत्रेण तत्र पूर्वरूपं तत्र क्षम्यतां मम मया यद् लिखितं तत्र किञ्चित् मुद्रणदोषः जातः एथितव्यम् एवं भवति तत् एथितव्यम् इति भवति तत्र उकारः आगतः क्षम्यताम् तत्र एथितव्य अम् तदनन्तरं पुनः अमिपूर्व इति सूत्रेण तत्र किं भवति अमिपूर्वः इति सूत्रेण तत्र पूर्वरूप एकादेशे इदानीम् एथितव्यम् इति रूपं भवति इदानीम् एतद् रूपं स्पष्टं जातम् इति मन्ये वयम् अग्रे गच्छामः तर्हि इदानीम् अग्रिमम् अस्ति इदानीम् अस्माकं हस्ते द्वितीयः प्रत्ययः अस्ति सः प्रत्ययः अस्ति अनियर् इति प्रत्ययः यथा तव्यत् तव्य अनियर् तव्यत् तव्यत् समानं भवति तव्यत् तव्यत् समानं भवति तृतीयः प्रत्ययः अस्ति अनियर् प्रत्ययः तर्हि प्रथमम् एध धातु सेट् अस्ति एध धातु अत्र इट् विषयः नास्ति अत्र एध धातु अनियर् इति प्रत्ययः तव्यत् तव्य अनियर् इति सूत्रेण अनियर् प्रत्ययः भवति अनियर् प्रत्ययः भवति चेत् वयं जानीमः प्रत्ययः तस्य अन्ते यः रेफः भवति हलन्त्यम् इति सूत्रेण तस्य इत्संज्ञा हलन्त्यम् इति सूत्रेण इत्संज्ञा उपदेशे अन्त्यं हल इत् स्यात् इति नियमः तत्र अन्तिमवर्णः इत् अस्ति तस्य पुनः तस्य लोपः इति लोपः भवति तस्य लोपः जातः तर्हि इदानीम् अस्माकं हस्ते अस्ति एध अनीय इति अस्ति एध अनीय इति भवति चेत् तत्र एवम् इदानीं द्रष्टव्यं भवति इदानीम् अनीय इति प्रत्ययः अस्ति वलादि प्रत्ययः नास्ति वलादि प्रत्ययः नास्ति वलादि प्रत्ययः नास्ति आर्धधातुकं शेषः इति आर्धधातुकसंज्ञा तु अस्ति एव कारणं तिङ् अथवा षित् एतद् भिन्नं सर्वम् आर्धधातुकम् अस्ति अनियर् प्रत्ययः अपि आर्धधातुकः परन्तु वलादि नास्ति वलादि नास्ति व अत्र अकारः अस्ति वलादि नास्ति वलादि इत्युक्ते कुतः आरभते हयवर्ट् इत्यत्र वकारात् आरभ्य हल् पर्यन्तम् अत्र तु प्रथमवर्णः एतस्य आगमस्य अकारः अप्रत्ययस्य अकारः अस्ति अकारः अस्ति इति कृत्वा एषः प्रत्ययः वलादि नास्ति इति कृत्वा तत्र इडागमः न भवति अत्र इडागमः न भवति किमर्थं वलादि नास्ति अत्र अकारः अस्ति आरम्भे तेन कारणेन अत्र किं भवति आर्धधातुकस्य इड्वलादेः इति सूत्रस्य प्रवृत्ति अत्र नास्ति आर्धधातुकस्य इड्वलादेः इति सूत्रस्य प्रवृत्ति कुत्र भवति यत्र वलादि प्रत्यये परे भवति अत्र वलादि प्रत्ययः नास्ति इति कृत्वा तत्र किं भवति अत्र सरलतया रूपं भवति इदानीं वयं पश्यामः किमपि तत्र विशेषतया करणीयं नास्ति एध धातोः प्लस् अनीय तर्हि किं भवति तत्र एवं भवति वर्णसम्मेलनं भवति अर्थात् एध प्लस् अनीय एधनीय इति भवति एधनीय इति जातं चेत् तत्र कृत्तद्धितसमासाश्च इति सूत्रेण तत्र प्रातिपदिकसंज्ञा कृदन्तमस्ति इति कृत्वा कृत्तद्धितसमासाश्च इति तत्र प्रातिपदिकसंज्ञा भवति चेत् प्रथमा एकवचने तत्र सुप्रत्ययः भवन्तः वदन्तु अग्रे किं भवति उकारस्य इत्संज्ञालोपः भवति रैट्
तदनन्तरं पुनः किं भवति? नपुंसकलिङ्गे रूपमस्ति, तर्हि कथं भवति? आम्, तत्र एथनीय इति अम् इति भवति, अम् इति भवति, अम् इति भवति। तदनन्तरं पुनः स्वयं तत्रैव पूर्वमुक्तम् अमि पूर्वः इति सूत्रेण किं भवति? पूर्वरूप एकादेशः भवति, पूर्वरूप एकादेशः भवति। एथनीयम् इति तत्र रूपं भवति, एथनीयम् इति रूपं भवति, एवं रूपं भवति, एथनीयम् इति प्रक्रिया भवति। सरला प्रक्रिया अत्र अस्ति। तत्र एथ धातु अनीयर् प्रत्ययः, रेफस्य इत्संज्ञालोपः, एथ अनीय, तदनन्तरम् एथनीयसु प्रत्ययः, एथनीयसु प्रथमा एकवचने इडागमः न भवति, तत्र सुप्रत्ययस्य उकारस्य संज्ञालोपः, एथनीयस्, अनन्तरम् एथनीय अम् इति भवति। अम् इति वयं जानीमः, अतो अम् इति सूत्रेण तत्र अम् आदेशः भवति नपुंसकलिङ्गे प्रथमा एकवचने। तदनन्तरं पुनः एथनीयम् इति रूपं भवति। तत्र एष एथनीयमिति तत्र उदाहरणं पश्यामः। एथितव्यम् एथनीयं त्वया इति प्रयोगः अस्ति। त्वया एथनीयं, त्वया एथितव्यम् इति तत्र अस्ति। तत्र एवमस्ति, अत्र प्रयोगः भावे प्रयोगः दत्तः अस्ति। भावे प्रयोगस्य वैशिष्ट्यं नाम वयं तत्र सूत्रे पश्यामः। तत्र सूत्रं वयं पश्यामः। तत्र तव्यतव्यानीयर् इति सूत्रमेव वयं पुनः गच्छामः। तत्र कश्चन नियमः उक्तः अस्ति, सः नियमः एकवारं द्रष्टव्यः। भावे औत्सर्गिकम् एकवचनं क्लीपत्वं च इति एतत् बहु महत्त्वपूर्णं वाक्यं। भावे औत्सर्गिकम् एकवचनं क्लीपत्वं च इत्युक्ते भावे प्रयोगे सामान्येन, औत्सर्गिकं नाम सामान्यम् इत्यर्थः। सामान्येन किं भवति? एकवचनं भवति, अर्थात् औत्सर्गिकम् एकवचनं भवति, अनन्तरं क्लीबत्वं च भवति, नपुंसकलिङ्गे प्रयोगः भवति। भावे प्रयोगे, भावे प्रयोगस्य वैशिष्ट्यम् एतत्। कर्मणि प्रयोगे तथा नास्ति। कर्मणि प्रयोगे कर्मणः लिङ्गानुसारं तत्र सर्वासु विभक्तिषु तत्र भवति। पुल्लिङ्गेपि रूपं भवति, नपुंसकलिङ्गेपि भवति, स्त्रीलिङ्गेपि भवति कर्मणि प्रयोगे। परन्तु भावे प्रयोगे तथा नास्ति। भावे औत्सर्गिकम् एकवचनं, तदनन्तरं क्लीपत्वं च इति तत्र एकः नियमः अस्माभिः ज्ञातव्यः। एतदहं प्रथमं मम वर्गे अहं विवरणं कृतवान् आसम्। यदा तत्र भावे प्रयोगे सर्वदा तत्र क्रियाविशेषणं एकवचनं भवति, अनन्तरं नपुंसकलिङ्गे भवति इति अहं पूर्वमेव उक्तवान्। एतानि सर्वाणि क्रियाविशेषणानि, एतानि क्रियापदानि न सन्ति, परन्तु क्रियाकार्यं सम्पादयति। यदा वयं वदामः खलु, यदा एकः विद्यालयः तत्र यदि प्रधानाध्यापकः यदि एकदिनं नास्ति चेत् तस्य सीनियर् मोस्ट् अपर शिक्षकः भवति, तस्मै इन्चार्ज् प्राचार्यः करोति, क्रियाविशेषणं नाम इन्चार्ज् क्रिया अस्ति। क्रियाविशेषणं कदापि क्रिया नास्ति, क्रियायाः कार्यं सम्पादयति तावदेव, परन्तु क्रियाविशेषणम् इति तस्मिन् विषये अहम् इतः परं यदा कालानुसारम् अहं प्रतिपादयामि। सिद्धा क्रिया अपि अस्ति, साध्या क्रिया अपि अस्ति, भिन्नः विषयः। एनिवे, वयम् अग्रे गच्छामः। इतोपि अग्रिमम् उदाहरणम् अस्ति। तत्र किञ्चित् चेतव्यश्चयनीयो वा धर्मः त्वया इति कर्मणि प्रयोगः दर्शितः। चिञ् धातु, चिञ्चयने इति धातु, अनिट् धातु अस्ति। चिञ्चयने इति चयनं करोति इति तत्र तस्मिन् अर्थे चि धातु अस्ति। चि धातोः प्रयोगः दर्शितः तत्र। तदर्थं कर्मणि प्रयोग, यदा त्वया धर्मः चेतव्यः, धर्ममार्गं चेतव्यं, चयनीयम् इत्यर्थः। तत्र चेतव्यः चयनीयः वा धर्मः त्वया इति अस्ति। धर्मः संग्रहणीयः इत्यर्थः, धर्मसंग्रहणं करणीयम् इत्यर्थः। तस्मिन् अर्थे त्वया धर्मः संग्रहणीयः चेतव्यः। तत्र धर्मः इति कर्म, धर्मः इति कर्म इत्युक्ते इति कारणेन अत्र यत् क्रियाविशेषणं भवति चेतव्यः इति, तत्रापि किं भवति?
चेतव्या इत्यस्यापि पुल्लिङ्गे प्रयोगः भवति। धर्मः इति पुल्लिङ्गशब्दः, धर्मः इति पुल्लिङ्गशब्दः तत्र धर्मः पुल्लिङ्गशब्दः इति कृत्वा अत्र क्रियाविशेषणमपि पुल्लिङ्गे भवति। अत्र धातु अस्ति चिञ् धातु अस्ति, मूलधातु अस्ति चिञ् धातु चयने इति अनिट् धातु अस्ति। चिञ् धातोः मूलधातु एवमस्ति चिञ् चयने। धातूनां विषये अहं सामान्यतः समयानुसारं विवरणं करिष्यामि। अत्र चिञ् धातोः अर्थः चयनार्थे भवति। अनन्तरं भवन्तः अपि तद् भवतां पुस्तकेषु अहं तद्दिने उक्तवान्, भवन्तः धातुपाठं पश्यति तर्हि तत्र एतानि विवरणानि भवन्तः द्रष्टुं शक्नुवन्ति। कारणं धातूनाम् एकवारं किञ्चित् अभ्यासः तु प्रयोगार्थम् अत्यन्तम् एतद् भवति। चिञ् धातु चिनोति इति रूपं भवति वर्तमानकाले प्रथमपुरुषे एकवचने। चिनोति चिनुतः चिन्वन्ति इति प्रयोगः भवति। उभयपदी अस्ति। चिनोति चिनुतः चिन्वन्ति इति उभयपदी धातु अस्ति। तेन कारणेन चिनोति इत्यपि रूपमस्ति, चिनुते इत्यपि रूपमस्ति। चिनोति इत्यपि रूपं भवति, चिनुते इत्यपि रूपं भवति। उभयपदी अस्ति। सकर्मकधातु अस्ति, अनिट् अस्ति। सकर्मकधातु अनिट्। यत्र सकर्मकधातु भवति चेदेव कर्मणि प्रयोगः भवति। यदि धातु सकर्मकः नास्ति तर्हि कर्मणि प्रयोगः न भवति, कर्तरि भावे च भवति। यदि धातु कर्मणि अस्ति चेदेव तत्र कर्मणि प्रयोगः भवति। सो चिञ् धातु विषये अहं सम्पूर्णं विवरणं दत्तवान्। चिञ् धातु उभयपदी, लट्लकारे वर्तमानकाले चिनोति इत्यपि रूपमस्ति, चिनुते इत्यपि रूपमस्ति। चयनम् अर्थः उभयपदी सकर्मकधातु अस्ति, सेट् अस्ति, क्षम्यताम्, अनिट् धातु अस्ति, अनिट् धातु अस्ति, इडागमः न भवति। सो वयं गच्छामः इदानीम्। अस्माकं हस्ते इदानीं चि इति धातु। भवन्तः वदन्तु तव्य तव्य अनियर इति सूत्रेण कः प्रत्ययः भवति? अत्र प्रथमं वयं स्वीकुर्मः तव्य प्रत्ययं स्वीकुर्मः। तव्य इति भवति। आर्धधातुकमस्ति, आर्धधातुकमस्ति, आर्धधातुकप्रत्ययः, अर्धधातुकः अस्ति प्रत्ययः। अत्र एवमस्ति, भवतां स्क्रीन् मध्ये द्रष्टुं शक्नुवन्ति। तत्र सूत्रमस्ति सार्वधातुक अर्धधातुकयोः इति सूत्रं। भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति? आम् महोदय। सार्वधातुक अर्धधातुकयोः इति सूत्रं। तत्र एवमस्ति, सार्वधातुके आर्धधातुके च प्रत्यये परे इगन्तस्य अङ्कस्य गुणादेशः भवति इति नियमः। इगन्तस्य अङ्कस्य, तत्र एवमस्ति, अङ्कं नाम यथा तव्यप्रत्ययः अत्र अस्ति। तव्यप्रत्ययः तत्र कस्माद् विहितः? चि इति धातोः विहितः। तेन कारणेन चि इति तव्यप्रत्ययस्य अत्र अङ्गम् अस्ति, अङ्गमस्ति अत्र चि इति अङ्गम्। तर्हि तत् कीदृशं भवेत्? इगन्तं भवेत्। यदि इगन्तः इगन्त अङ्गमस्ति, इगन्तं नाम इ उ ऋ लृ इति वर्णाः यदि अन्ते भवति अङ्कस्य, तर्हि तत्र इगन्तम् अङ्गम् इत्युच्यते। अत्र चि इति इगन्तम् अङ्गम् अस्ति। किमर्थम्? अत्र अन्तिमस्वरः अस्ति इ, तर्हि इगन्तम् अस्ति। इ अन्ते अस्ति चेदपि इगन्तं भवति, उ भवति चेदपि भवति, ऋ भवति चेदपि भवति, लृ भवति चेदपि भवति। इगन्त अङ्गस्य किं भवति? गुणः भवति। सार्वधातुके आर्धधातुके च प्रत्यये परे, सार्वधातुके आर्धधातुके उभयत्रापि भवति। अत्र केवलम् आर्धधातुकस्य इति नास्ति, उभयत्रापि भवति। सार्वधातुकप्रत्यये परेपि भवति, आर्धधातुकप्रत्यये च परे किं भवति? इगन्तस्य अङ्कस्य गुणादेशः भवति।
इकान्तस्य अङ्गस्य गुणादेशः भवति। अर्थात् अत्र पश्यामः वयम् अत्र अस्ति अस्माकं हस्ते इगन्तम् अस्ति, इ अस्ति। इ इत्यस्य इदानीं सार्वधातुक आर्धधातुके परे इति उक्तम्। अत्र तव्य इति आर्धधातुक प्रत्ययः किमपि भवतु, सार्वधातुकं वा भवतु आर्धधातुकं वा भवतु, इगन्तस्य अङ्गस्य गुणः भवति इति उक्तम्। इगन्तस्य अङ्गस्य गुणः भवति चेत् इकारस्य गुणः भवति चेत् कः वर्णः भवति? इकारस्य गुणः भवति चेत् किं भवति? एकारः भवति। इकारस्य गुणः नाम एकारः। तर्हि किं भवति रूपम् इदानीं? चेतव्य इति अभवत्। इकारस्य गुणे चेतव्य इति अभवत्। तर्हि तत्र इदानीं मिलित्वा वर्णमेलनेन सह चेतव्य इति जातम्। इदानीं भवन्तः जानन्ति कृत्तद्धितसमासश्च इति सूत्रेण प्रातिपदिकसंज्ञोत्तरं तत्र प्रथमा एकवचने तत्र सुप्रत्ययः, सुप्रत्ययस्य उकारस्य तत्र सकार इदानीं तत्र सुप्रत्ययस्य उकारस्य संज्ञालोपः चेतव्य स इति जातमस्ति। इदानीम् अस्माकं हस्ते रूपमस्ति चेतव्यः इति पुल्लिङ्गं रूपम्। पुल्लिङ्गं रूपमस्ति चेत् भवन्तः जानन्ति, बहवः पठितवन्तः, तत्र किं भवति? पुल्लिङ्गप्रत्ययः इति प्रत्ययः यदि अत्र रूपं पुल्लिङ्गे अस्ति चेत् सकारस्य किं भवति? तत्र एकं सूत्रमस्ति ससजुषोरुः इति सूत्रम्। तेन सूत्रेण किं भवति? तत्र ससजुषोरुः इति सूत्रेण ऋत्वं भवति। सकारस्य स्थाने ऋत्वं भवति। ऋत्वं भवति चेत् किं भवति? सूत्रमस्ति ससजुषोरुः इति सूत्रम्। भवन्तः नोट् कृत्वा स्थापयितुं शक्नोति ये न जानन्ति। ससजुषोरुः इति सूत्रम्। ससजुषोरुः इति सूत्रेण तत्र ऋत्वं भवति। तत्र अहम् अनिवार्यसूत्राणि अहं दर्शयामि अष्टाध्यायीतः। सर्वसूत्राणि दर्शयति चेत् महान् समयः भवति। तत्र किं भवति? इदानीं चेतव्य र इति अभवत्। चेतव्य र इदानीं तस्य र इत्यस्य किं भवति? तत्र र इत्यस्य खरवसानयोर्विसर्जनीयः इति एकं सूत्रं। किं सूत्रमस्ति? खरवसानयोर्विसर्जनीयः इति सूत्रम्। पश्यतु, अत्र एतत् सूत्रं भवन्तः एकवारं नोट् कृत्वा स्थापयन्तु। खरवसानयोर्विसर्जनीयः इति सूत्रम्। तेन सूत्रेण किं भवति? तत्र खर अवसानयोर् तत्र अन्तिम यः रेफः भवति, पदान्ते विद्यमानस्य रेफस्य खरि अवसाने वा परे विसर्गः भवति इति नियमः। एतत् नियमं भवन्तः नोट् कृत्वा स्थापयन्ति सरलतया अवगन्तुं शक्यते। यदि पदस्य अन्ते रेफः भवति, अन्यथा रेफोत्तरं यदि खर प्रत्याहारस्य वर्णः भवति चेत् किं भवति? तत्र किं भवति? पदान्ते विद्यमानस्य रेफस्य खरि परे अथवा अवसाने वा परे किं भवति? विसर्गः भवति। तत्र विसर्गः भवति इति एतं सूत्रम् एकवारं स्मरति इति वरं भवति। खरवसानयोर्विसर्जनीयः सूत्रद्वयम् अस्माभिः अस्मिन् सन्दर्भे तत्र अधिकं चिन्तनीयम् आपतितं। तद् एकं तु खरवसानयोर्विसर्जनीयः, द्वितीयं सूत्रमस्ति ससजुषोरुः। यदा सकारस्य एतेन सूत्रेण ऋत्वं भवति। एतत् सूत्रं किमस्ति? ससजुषोरुः इति सूत्रं। ससजुषोरुः इति सूत्रं भवति। तत्र एतेन सूत्रेण ऋत्वं भवति। खरवसानयोर्विसर्जनीयः इति सूत्रेण किं भवति? विसर्गः भवति इति अस्माकम् इदानीं रूपसिद्धि अभवत्। पश्यतु एकवारं। ची धातु चिह्नचयने ची धातोः तव्यप्रत्ययः, तदनन्तरं तत्र सार्वधातुक अर्धधातुकयोः इति सूत्रेण गुणः चेतव्य, तदनन्तरं पुनः इदानीं चेतव्य इति जातं। तत्र प्रातिपदिकसंज्ञा कृत्तद्धितसमासश्च इति, तदनन्तरं प्रथमा एकवचने पुल्लिङ्गे सुप्रत्ययः, सुप्रत्ययस्य उकारस्य संज्ञा चेतव्य स, तत्र ससजुषोरुः इति सूत्रेण तत्र ऋत्वं, तद् ऋत्वोत्तरं पुनः किं भवति? तत्र ससजुषोरुः इति ऋत्वं, चेतव्य र,
तदनन्तरं ससजु खरवसानयोर्विसर्जनीयः इति सूत्रेण तत्र विसर्गः तर्हि चेतव्यः इति अस्माकं रूपं जातम्। तदनन्तरम् एतस्मादेव कर्मणि प्रयोगे अनियर् प्रत्ययस्यापि रूपं वयं पश्यामः। प्रत्ययः अस्ति अनियर्। अनियर् प्रत्ययेपि एवमेवं भवति। अनियर् प्रत्ययस्य तत्र रेफस्य लोपः भवति, रेफस्य संज्ञालोपः भवति। तदनन्तरं ची तत्र किं भवति, सार्वधातुकार्धधातुकयोः इति सूत्रेण अत्र गुणः भवति। चे अनीय इति रूपं भवति। अनीय इति रूपं भवति। तदनन्तरं पुनः किं भवति चेत् चे इति अस्ति। चे अनन्तरं पुनः अनीय इति अस्ति। तत्र अनीय इति अस्ति कृत्वा तत्र वयं जानीमः तत्र किं भवति एचो यवायावः इति सूत्रं वयं सन्धिनियमान् वयं जानीमः। तत्र एचः क्रमात् ए अय अव आय आव इति भवति। यदि एकारः भवति अयादेशः, अनन्तरं तत्र एवं भवति। तेन एचो यवा तत्र पश्यामः। तत्र एतेन सूत्रेण एतत् सूत्रं स्मरतु एकवारं, सन्धिसूत्रम्। एतेन सूत्रेण किं भवति, ए इत्यस्य स्थाने अय, ओ इत्यस्य स्थाने अव, ऐ इत्यस्य स्थाने आय, औ इत्यस्य स्थाने आव इति आदेशः भवति। पश्यतु भवन्तः सन्धिनियमान् भवन्तः जानन्ति, न जानाति इति कृत्वा न, परन्तु ये नवीनाः भवन्ति तेषां कृते एकारस्य स्थाने अयादेशः भवति। तर्हि किं भवति, मते इति एकम् उदाहरणं पश्यतु। मत अय इति मत इति, तत्र मते इति कथं भवति, मत इति भवति प्रक्रिया। ओकारस्य उदाहरणमस्ति धेनो इति, धेनविति इति अवादेशः भवति। ऐकारस्य स्थाने आय आदेशः भवति। वन्दै इति, तत्र वन्द आय इति वन्दा इति रूपं भवति। औकारस्य स्थाने आवादेशः भवति। बालौ इति बाल आव इति बालाविति तत्र रूपं भवति। तत्र एचो यवायावः तत्र सूत्रस्य सूत्रम् एचः पदच्छेदः एवमस्ति। एचः अय अव आय आवः इति अत्र नियमः भवति। एच वर्णानां स्थाने संहितायां स्वरे परे क्रमेण अय अव आय आव एते आदेशाः भवन्ति इति तत्र नियमः भवति। एतं नियमं भवन्तः जानन्ति, अहं जानामि भवन्तः जानन्ति इति कृत्वा, परन्तु मम सन्तोषाय विवरणं कृतवान् अहं। भवन्तः न जानन्ति इति न। तर्हि अयादेशः भवति। अयादेशः भवति चेत् किं भवति, तत्र एकनिमेषः, च इति भवति खलु। च इति भवति। एकारस्य स्थाने किं भवति, अय इति आदेशः भवति। तदनन्तरम् इदानीम् अनीय इति भवति। पश्यतु, च इति एकारस्य स्थाने अयादेशः जातः। च अय अनीय इति आनीय इति भवति। तत्र एवं भवति। च अय इति भवति चेत् इदानीं वयं तद् वर्णयोजनं कुर्मः। तर्हि एवं रूपं भवति, चयनीय इति रूपं भवति। चयनीय इति रूपं भवति चेत् चयनीय शब्दात् पुनः तत्र प्रथमा एकवचने सुप्रत्ययस्य पुनः अकारस्य लोपः। अहम् अत्र विस्तरेण एतद् वदामि, भवताभिः कदाचित् अन्यान् पाठयन्ति, तर्हि एतत् स्पष्टरूपेण वक्तव्यमस्ति। तेन कारणेन अहम् एतत् पूर्णं प्रक्रियां दर्शितवान्। तत्र चयनीय स, इदानीं ससजुषोरुः इति सूत्रेण तत्र किं भवति, तस्य ऋत्वं भवति चयनीय र इति भवति। चयनीय र इति अभवत्, तत्र चयनीय र इति भवति। तदनन्तरं पुनः घरवसानयोर्विसर्जनीयः इति सूत्रेण तत्र विसर्गस्य स्थाने रेफस्य स्थाने विसर्गः भवति। एवं पश्यतु इति प्रक्रिया भवति। प्रथमं ची धातु,
अनीय प्रत्यय अनीयर रेपस्य लोपः सार्वधातुकार्थधातुकयोः इति गुणः चे अनीय तदनन्तरं च एचोयवायावः इति अयादेशः च अय अनीय तन्मिलित्वा चयनीय प्रथमा एकवचनं पुल्लिङ्गशब्दः चयनीय सु तदनन्तरं तत्र उकारस्य इत्संज्ञालोपः चयनीया स तदनन्तरं चयनीया र तदा चयनीया र इति कृत्वा चयनीयः इति खरवसानयोः विसर्जनीयः इति तत्र रूपं भवति। इति चेतव्यः चयनीयः वा धर्मः त्वया इति विषयः इदानीम् अत्र समाप्तः। तदनन्तरं तत्र वयं सूत्रं पुनः तत्र गच्छामः। तत्र एकं वार्तिकम् अस्ति। तत्र वार्तिकमस्ति एकं वयं पश्यामः। वसेः तव्यत् कर्तरि नीच इति एकं वार्तिकं। तत्र पश्यतु वसेः तव्यत् कर्तरि नीच इति एकं वार्तिकं। तत्र वार्तिकस्य विवरणं करणीयम् अस्ति। तत्र कर्तरि अर्थे तत्र तव्यप्रत्ययं विधानं करोति। कर्तरि अर्थे पश्यति कर्तर्थे तत्र किमस्ति कर्तरि अर्थे प्रक्रिया तत्र वदति। किं भवति सूत्रे किम् अस्ति तत्र वसेः वसधातु अस्माभिः द्रष्टव्यं भवति। वसधातोः किं भवति इत्युक्तं तत्र किं भवति वस इति धातु वसधातु निवासार्थे अस्ति। वसधातु भुवादि प्रयोगे तत्र वसति इति प्रयोगः भवति। तत्र वसधातु अनिट् भुवादि मध्ये भवति। वसति वसतः वसन्ति इति अस्ति। तर्हि वसधातोः तव्यप्रत्ययः भवति कर्तरि कर्तरि भवति निच्च इति उक्तं। तत्र एवमेवं तत्र नियमः वसुधातोः वयं पश्यामः चेत् कर्त्रार्थे तव्यत् प्रत्ययः भवति। तस्य निद्वद्भावः अपि भवति इत्युक्तं। तद् प्रत्ययः नित्तिव चिन्तनीयम् इति भवति। वयं जानीमः यदि कस्यचित् नित्वमस्ति तर्हि किं भवति नित्तिति भवति चेत् तस्य पुनः गुणवृद्धिः भवति इति वयं जानीमः। तत्र गुणः अपि भवति अथवा वृद्धिः भवितुम् अर्हति नित् अस्ति चेत्। तत्र निद्वद्भावः वक्तव्यः। निद्वद्भावः इति वस्तुतः तव्यत् इति प्रत्ययः। तव्यत् प्रत्यये तकारः इत् अस्ति। अहं दर्शयामि, भवन्तं दर्शयामि एकवारम्। एकनिमेषः। धातुः अस्ति अस्माकं हस्ते वस्। एकः विशेषनियमः वार्तिककारः वदति। तत्र वार्तिकमस्ति वसधातु। वसधातोः अर्थः निवासः इत्यर्थे। वसधातोः प्रयोगः कस्मिन् अर्थे वसधातु वसनिवासे। वसधातु वसनिवासे भुवादिगणे अस्ति परस्मैपदी। अकर्मकधातु अनिट् अस्ति। अस्तु, वसुधातोः प्रत्ययः अस्ति तव्यत् इति प्रत्ययः। अनेन वार्तिकेन किं भवति तव्यत् इति भवति। अनन्तरं तव्यत् इति अस्ति। वस्तुतः अत्र तकारः इत्यस्ति। तर्हि तित् अस्ति। तकारस्य लोपः भवति। परन्तु तर्हि एतद् वस्तुतः तकारलोपः इत्युक्ते एतत् वस्तुतः किं भवति एतत् तित् अस्ति। एतस्य तकारः इत्यस्ति, तित् अस्ति। परन्तु एतत् तित् तत् किं वदति आचार्यः तित् इत्यस्य तित् इति न द्रष्टव्यम्। एतस्य एक अतिदेशः क्रियते, आरोपः क्रियते। कीदृशः आरोपः क्रियते तत्र नित् इति आरोपः क्रियते। किं करोति एतद् तित् इति न गणनीयम्। एतस्य कथं गणनीयम् इति वदति नित् इति गणनीयं भवति इति भवति। अत्र एतद् नकारः इति करणीयं। नित् इति करणीयम् इति अर्थात् निद्वद्भावः इत्युच्यते। यदा कुत्रचित् एवम् अस्ति आचार्यस्य प्रयोगः अस्ति एवं किं भवति निद्वत् प्रयोगः इति तत्र क्रियते। आचार्यः कुत्रचित् एतादृशप्रयोगाः दृश्यन्ते। अर्थात् प्रत्ययः एकः भवति, तदनन्तरं पुनः
तस्य किं भवति एतत् नित् अस्ति तित् अस्ति चेत् अपि एतस्य निद्वत् करणीयम् अर्थात् नित् इव एतत् चिन्तनीयम् इति अस्ति। तर्हि निद्वत् भावः भवति चेत् किं भवति इत्युक्ते तत्र एवं नियमः अस्ति। अहं दर्शयामि भवन्तम् एकं सूत्रं तत्र इदानीं पश्यामः। वसुधातु वसुधातोः तव्यत् प्रत्ययः तकारस्य इत्संज्ञालोपः तेन सह एतस्य तव्यत् प्रत्ययस्य निद्वत् एतस्य ट्रीट्मेंट करणीयं। नित्तिव तित् अस्ति परन्तु नित्तिव यदि नित्त भवति चेत् तत्र एकः नियमः अस्ति। सः नियमः अस्ति तत्र अत उपधायाः इति एकं सूत्रमस्ति। किं सूत्रम्? अत एतत् सूत्रं द्रष्टव्यं। तेन कारणेन अहम् अत्र इदानीं स्वीकृतवान्। किमर्थम् इत्युक्ते अत उपधायाः इति सूत्रम् अस्माकं कृते महत्त्वपूर्णमस्ति। कारणम् अग्रेपि एतस्य इतोपि प्रयोगे अस्माकम् आवश्यकता अस्ति। सूत्रमस्ति, भवन्तः नोट् कुर्वन्तु। अत उपधायाः इति सूत्रम्। एतेन सूत्रेण तत्र वृद्धिः भवति। अत उपधायाः एतस्य सूत्रस्य विवरणेन सह इदानीम् एतस्य सूत्रस्य विवरणं वयं श्वः पश्यामः। किञ्चित् अत्र अधिकं विवरणमस्ति। इदानीं समयः अपि अग्रे गतः। तेन कारणेन अहम् अत्र इदानीं तिष्ठामि। एतया प्रक्रियया सह वयम् अत उपधायाः इति सूत्रविवरणेन सह वयं पुनः श्वः आरम्भं कुर्मः। तदा श्वः अहम् एतस्य पूर्णविवरणं करिष्यामि।